तन्दशहोतगो संतं दशहोते त्याचक्षते परो क्षेना परोक्ष प्रिया इवहि देवा आत्मन्ना वन्नित्या मंत्रयता तस्मै सप्तमगोहत प्रत्यश्रणात् सप्तहोत भवते सप्तहोत हवैनामैषः तम्बा एतगो सप्तहोतगो संतं सप्तहोते याचक्षते परो क्षेणा परोक्ष प्रिया इव हि देवा आत्मन्ना मन्नित्या मंत्रयता तस्मै षट्ठगोहतः प्रत्यशृणोत् षड्भोता भवते षड्भोता हवैनामैषः तम्बा एतगो षड्भोतगो संतं षड्भोते त्याचक्षते परो क्षेणा परो प्रिया इव हि देवा आत्मन्ना मन्नित्या मंत्रयता तस्मै पञ्चमगोहतः प्रत्यशृणोत् स पञ्चहोतो भवते पञ्चहोता हवैनामैषः तम्बा एतं पञ्चहोतगं संतं पञ्चहोते त्याचक्षते परो क्षेणा परोक्ष प्रिया इव हि देवा आत्मन्ना मन्नित्या मंत्रयता तस्मै चतुर्थगोहतः प्रत्यशृणोत् स चतुर्होतो भवते चतुर्होतो हवैनामैषः तम्बा एतं चतुर्होतगं संतं चतुर्होते त्याचक्षते परोक्षेणा परोक्षप्रिया इव हि देवा तमब्रवीत् त्वं वै मे निष्ठगोहत प्रत्यश्रौषे त्वयैनानाख्यातारयिते तस्मा नहैनागश्चतुर्होतारये याचक्षते तस्मा शत्रुजः पुत्राणागं हृद्यतमः नेदिष्ठ हृद्यतमः नेदिष्ठ ब्रह्मणो भवति य एवं वेद जीवातुश्च जीवातुर्जीवातुश्च मे च जीवातु
देवतश्च मे चमे मे च चमे दीर्घायुत्वं दे घायुत्वं मे च चमे दीर्घायुत्वं मे दीर्घायुत्वं दीर्घायुत्वं मे मे दीर्घायुत्वं च च दीर्घायुत्वं मे मे दीर्घायुत्वं च दीर्घायुत्वं च च दीर्घायुत्वं दीर्घायुत्वं च मे मे च दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वमिति दीर्घायो त्वं च मे मे च च मे न मित्रम न मित्रं मे च च मे न मित्रम् मे न मित्रम न मित्रं मे मे न मित्रं च च न मित्रं मे मे न मित्रं च अनमित्रं च च न मित्रम न मित्रं च मे मे च न मित्रम न मित्रं च मे च मे मे च च मे भयम भयं मे च च मे भयम् मे भयम भयं मे मे भयं च च भयं मे मे भयं च अभयं च च भयम भयं च मे मे च भयम भयं च मे च मे मे च च मे सुखं मे च च मे सुखं मे सुखगो सुखं मे मे सुखं च च सुखं मे मे सुखं च सुखं च च सुखगो सुखं च मे मे च सुखगो सुखं च मे सुखमिति सुखम् च मे मे च च मे शयन गो शयनं मे च च मे शयनं मे शयन गो शयनं मे मे शयनं च च शयनं मे शयनं च शयनं च च शयन गो शयनं च मे मे च शयन गो शयनं च मे मे च च मे सोषा सोषा मे च च मे सोषा मे सोषा सोषा मे मे सोषा च च सोषा मे मे सोषा च च सोषा सोषा च मे मे च सोषा च मे सोषेति सो उषा च मे मे च च मे सुदिनगो सुदिनं मे च च मे सुदिनं मे सुदिनगो सुदिनं मे मे सुदिनं च च सुदिनं मे मे सुदिनं च च सुदिनगो सुदिनं च मे मे च सुदिनगो सुदिनं च मे सुदिनमिति सुदिनं च मे मे च च मे महिति मे फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुरासीन्महामुने श्रियः कान्ताय कल्याणनिधये निधये धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
I don't know.
गोविंदा।